महाभारतम् शिखण्डिवृत्तान्तः। दुर्योधनेन पृष्टः भीष्मपितामहः उभयपक्षयोः सेनस्य स्वरूपं विस्तरेण विवृतवान्। शिखण्डिप्रस्तावः यदा आगतः तदा सः अवदत् यत् अहं तं न मारयिष्यामि। सः स्वयं युद्धं कर्तुम् आगमिष्यति चेदपि अहं तं मारयितुं शस्त्रं न उन्नेष्यामि इति। एतत् श्रुत्वा दुर्योधनः अपृच्छत्, शत्रून् सर्वान् नाशयिष्यामि इति भवता एव प्रतिज्ञा कृता, तथापि शिखण्डिनं न मारयिष्यामि इति किमर्थम् उच्यते इति। तदा भीष्मः अवदत्, सा च काचित् दीर्घा कथा। प्रसङ्गवशात् तद्विषये चर्चा आगता इत्यतः तां विस्तरेण कथयिष्यामि। मम पिता शन्तनुः दीर्घकालं यावत् राज्यं परिपालितवान्। तस्य दिवङ्गतेः अनन्तरं मया चित्राङ्गदः सिंहासने उपवेशितः। सः यदा अकालमरणं प्राप्तवान् तदा मम मार्गदर्शनं प्राप्नुवन् विचित्रवीर्यः शासव्यवस्थाभारं स्वीकृतवान्। तस्य विवाहविषये मम चिन्ता आरब्धा। यतः पराक्रमेण कस्याञ्चित् हृदयं जेतुं स्वयंवरे विजयं प्राप्तुं वा तस्य सामर्थ्यं न आसीत्। अत्रान्तरे काशीराजः स्वपुत्रीणां स्वयंवरम् आयोजितवान्। तासां नाम आसीत् अम्बा, अम्बिका, अम्बालिका चेति। स्वयंवरार्थं सर्वे निमन्त्रिताः आसन्। विचित्रवीर्यस्य सामर्थ्यम् अपर्याप्तम् इत्यतः अहम् एव एकाकी काशीं गतः। मया उपस्थितानां राज्ञां सामर्थ्यं जागरूकतया परिशीलितम्। ततः ताः तिस्रः राजकुमारीः अपि रथे आरोप्य सर्वान् राज्ञः उद्दिश्य, अहं महाराजस्य शन्तनोः पुत्रः भीष्मः अस्मि। अहम् एताः तिस्रः राजकुमारीः नयन् अस्मि। यदि कस्यचित् सामर्थ्यं स्यात् तर्हि सः मां निरुध्य एताः वशीकर्तुम् अर्हति इति अघोषयम्। एतत् श्रुत्वा क्रुद्धाः सर्वे राजानः सम्भूय युगपत् आक्रमणं कृतवन्तः। चतुस्पृक्षु दिक्षु माम् आवृत्य स्थितवन्तः ते। किन्तु मया यदा सर्वासु दिक्षु बाणवर्षणं कृतं तदा भीताः ते पलायितवन्तः। अहं तिस्रः कन्यकाः सत्यवत्यै समर्प्य अवदम्, अम्ब, काशीराजस्य पुत्रीः स्वयंवरात् अपहृत्य आनीतवान् अस्मि। एताः विचित्रवीर्यस्य पत्न्यः भविष्यन्ति। विवाहसन्नाहं करोतु भवती इति। एतत् श्रुत्वा सत्यवती नितरां सन्तुष्टा। यदा विवाहसन्नाहः आरब्धः तदा काशीराजस्य ज्येष्ठपुत्री अम्बा नाम उक्तवती, अहं साल्वराजे अनुरागवती अस्मि। सोऽपि माम् इच्छति। विवाहार्थम् आवाम् उभौ अपि सिद्धौ आस्व। तदभ्यन्तरे भवता अहम् आनीता। आवयोः अनुरागं पिता न जानाति। अहं साल्वराजसमीपं प्रेषणीया इति सविनयं प्रार्थये इति। अहं मात्रा सत्यवत्या पुरोहितेन च सह समालोच्य अम्बां सगौरवं साल्वसमीपं प्रेषितवान्। किन्तु साल्वराजः तां परिणेतुम् अनिच्छन्, भीष्मेण बलात् नीतां भवतीम् अहं परिणेतुं न इच्छामि। भवत्याः विषये भीष्मस्य एव अधिकारः। यदि सोऽपि भवतीं न परिणयेत् तर्हि भवती स्वतन्त्रतया यथेच्छं कर्तुम् अर्हति। अहं तु सर्वथा न परिणेष्यामि इति अवदत्। अम्बा पुनः पुनः परिणयं सम्प्रार्थितवती, किन्तु साल्वेन अन्ते अपि निराकृतिः एव प्रदर्शिता। अहं ताम् अपहृतवान् इत्यतः अम्बा मयि कोपं प्राप्तवती। प्रतीकारं साधयिष्यामि एव इति प्रतिज्ञां कृतवती च। साल्वेन निराकृता अम्बा
शैखावत्यऋषेः आश्रमं गतवती स्वव्यथां निवेदितवती च। तदा मुनिः अवदत्, अत्र तपस्विनः एव वसन्ति, अतः वयं भवत्याः साहाय्यं किमपि कर्तुं न शक्नुमः इति। अहं जीवने नितरां निराशा अस्मि, अतः अहम् अपि तपः आचरिष्यामि, मां तपस्वाविधिं बोधयतु इति निवेदितवती अम्बा। तपस्या नितरां कठिना, अतः पितुः समीपं गमनम् एव वरम् इति बोधितवन्तः सर्वे मुनयः। किन्तु अम्बा एतत् न अङ्गीकृतवती। तत्काले होत्रवान् नाम कश्चन राजर्षिः तम् आश्रयम् आगतः। सः अम्बायाः बन्धुः अपि। सः अम्बायाः कथां श्रुत्वा अवदत्, वत्से, तपश्चरणं कोमलकायैः कर्तुं न शक्यम्। अन्यच्च कौटुम्बिकेच्छाः तपस्यामार्गे विघ्नकारिकाः भवन्ति। यदि साल्वराजः भवत्याः परिणयं न अङ्गीकरोति, तर्हि भवती भीष्मसमीपम् एव प्रतिगच्छतु, भीष्मम् एव परिणयं प्रार्थयतु। तदीयः गुरुः परशुरामः अत्र साहाय्यं कर्तुम् अर्हति। यदि भीष्मः परिणयं निराकुर्यात्, तर्हि परशुरामः आदेशद्वारा वा विवाहं कारयेत्। अपेक्षायां सत्यां भवत्याः पक्षस्य समर्थकत्वेन युद्धम् अपि कुर्यात् सः इति। तदनन्तरदिने एव सौभाग्यवशात् परशुरामः महेन्द्रपर्वततः तम् आश्रमम् आगतः। होत्रवान् अम्बायाः कथां निवेद्य, एतस्याः समस्यायाः निवारणार्थं भवता कोऽपि उपायः करणीयः इति प्रार्थितवान्। परशुरामः अम्बाम् अवदत्, वत्से, भवतीयम् इच्छति सः एव यथा भवतीं परिणयेत् तथा व्यवस्थाम् अहं करिष्यामि। अतः वदतु, भवती साल्वसमीपं गन्तुम् इच्छति उत भीष्मसमीपम् इति। मम कष्टपरम्परायाः कारणं भीष्मः एव। यदि सः मां बलात् अपहृतवान् न स्यात्, तर्हि साल्वराजः मम परिणयं न निराकृतवान् स्यात्। वस्तुतः साल्वः इदानीम् अपि मयि अनुरागवान् अस्ति एव, तथापि अपवादभयात् मां न परिणयति सः। यतः भीष्मः मां बलात् नीतवान्, अतः सः एव मां परिणयेत्। अन्यथा प्रतीकारः करिष्यते एव मया। तस्य वधम् एव लक्ष्यीकृत्य तपस्यां करिष्यामि अहम् इति उक्तवती अम्बा। भीष्मः भवतीं यथा परिणयेत् तथा आदेशम् अहं करिष्यामि। तेन निराकृतिः दर्शिता चेत् युद्धं करिष्यामि, किन्तु तं संहर्तुं तु मम सामर्थ्यं नास्ति इति उक्त्वा परशुरामः कैश्चित् ऋषिभिः सह ततः प्रस्थाय सरस्वतीनदीतीरे स्थिते कुरुक्षेत्रे तिष्ठन् मह्यम् आगमनसन्देशं प्रेषितवान्। अहं गवा ब्राह्मणैः च सह गत्वा तं नमस्कृत्य यथोचितं सत्कृतवान्। सः माम् अवदत्, भीष्म, आजीवब्रह्मचर्यं प्रतिज्ञातं भवता। एवं स्थिते किमर्थं वा अम्बा नीता बलात्कारेण? नीता सा भवता तु न परिणीता। ततः तस्याः जीवनं शोकवहं जातम्। इदानीं को वा तां परिणयेत्? भवत्कारणतः साल्वः तस्याः परिणयं निराकृतवान्, अतः भवता एव सा परिणेतव्या इति। तदा मया उक्तं, मया विचित्रवीर्यस्य निमित्तं काशीराजस्य तिस्रः पुत्र्यः बलात् आनीताः। मन्निमित्तं ताः न आनीताः इति तु सर्वैः ज्ञायते एव। ब्रह्मचारित्वेन आजीवनं तिष्ठामि इत्येषा मम प्रतिज्ञा सर्वथा अविचला। देवेन्द्रम् अपि अहं सम्मुखीकुर्याम्, किन्तु प्रतिज्ञाभङ्गं तु न अङ्गीकुर्याम्। अम्बा साल्वराजसमीपं गन्तुं, तम् एव परिणेतुं च इच्छां प्रकटितवती।
अतः सगौरवं सा प्रेषिता मया। साल्वराजः एतस्याः परिणये निराकृतिं दर्शितवान्। एतस्मिन् प्रकरणे मम को वा दोषः इति। एतत् श्रुत्वा परशुरामस्य क्रोधः प्रवृद्धः। सः क्रोधेन आज्ञापयत्, अम्बा भवता परिणेतव्या एव, अन्यथा अहं भवतः संहारं करिष्यामि इति। अहं तेन सह युद्धं कर्तुं न ऐच्छम्, यतः सः मम गुरुः। अतः अहम् अवदत्, भवान् अस्त्रशस्त्रज्ञानदाता मम गुरुः। भवता सह अहं कथं वा युद्धं कुर्याम्, सर्वथा असम्भवम् एतत् इति। एवं तर्हि अम्बां परिणयतु इति आदिशत् सः। प्रतिज्ञाभङ्गात् अपि युद्धं मरणम् एव वा प्रियतरं मम। केनापि कारणेन प्रतिज्ञाभङ्गं तु अहं न करोमि। यदि युद्धम् एव शरणं, तर्हि तदर्थम् अपि सन्नद्धः एव अस्मि अहम् इति अहं विनयेन अवदम्। परशुरामः स्वनिश्चयपरिवर्तनं न ऐच्छत्। अहम् अपि प्रतिज्ञाभङ्गं न ऐच्छम्। अतः युद्धम् अपरिहार्यं जातम्। अहं हस्तिनापुरम् आगत्य मातरं सत्यवतीं सर्वं निवेद्य तस्याः आशीर्वादं प्राप्य कुरुक्षेत्रं गतवान्। परशुरामः युद्धार्थं माम् एव प्रतीक्षमाणः आसीत्। आवयोः युद्धं द्रष्टुम् अनेके ऋषिमुनयः गणरूपेण तत्र उपस्थिताः आसन्। आवयोः युद्धम् आरब्धम्। 24 घण्टाः युद्धं प्रवृत्तम्। अन्ते पराजितः परशुरामवर्यः अम्बाम् अवदत्, दृष्टं खलु भवत्या एव, अहं भीष्मं संहर्तुं न शक्नोमि, अतः भवती एव तं शरणं गच्छतु इति। किन्तु अम्बा शरणागतिं निराकृतवती। ततः यमुनातटे उपविश्य 12 वर्षाणि तपः कृतवती सा। तस्याः सहोदरः तां गृहं नेतुम् इच्छति स्म। अतः तेन विविधाः विघ्नाः उत्पादिताः। तथापि अविचला सा एकाग्रमनसा तपः कृतवती। तस्याः तपसा सन्तुष्टः शिवः प्रत्यक्षीभूय अपेक्षितं वरं याचताम् इति अवदत्। मया युद्धे भीष्मस्य वधः यथा कर्तुं शक्येत तथा वरेण अनुगृह्णातु इति प्रार्थितवती सा। तदा शिवः अवदत्, अग्रिमजन्मनि स्त्रीरूपेण भवत्याः जन्म भविष्यति, किन्तु कालान्तरे भवती पुरुषरूपं प्राप्य युद्धे भीष्मं संहर्तुं शक्ता भविष्यति इति। प्रतीकारसाधने महती त्वरा अम्बायाः। अतः सा शीघ्रं मरणं प्राप्तुं चेत् पुनर्जन्म अपि शीघ्रम् एव प्राप्यते इति निर्णीय चिताप्रवेशेन इहलोकव्यवहारं समापितवती। अग्रिमजन्मनि सा द्रुपदस्य अपत्यत्वेन जन्म प्राप्तवती। द्रुपदः मत्तः पराजयं प्राप्य प्रतीकारार्थम् अवकाशं प्रतीक्षमाणः आसीत्। तेनापि मत्संहारपुत्रप्राप्तीच्छा तपः कृतम्। तपसः अन्ते शिवः तम् अवदत्, भीष्मसंहारकः भवतः गृहे आदौ स्त्रीरूपेण जन्म प्राप्स्यति, किन्तु अनन्तरकाले पुरुषत्वं प्राप्य भीष्मं संहरिष्यति इति। गच्छता कालेन द्रुपदपत्न्यां स्त्रीशिशुः उत्पन्नः, किन्तु द्रुपदः उद्घोषितवान् यत् पुत्रोत्सवः जातः इति। रहस्यगोपनार्थं स च स्त्रीशिशुः बालत्वेन एव पोषितः। यतः द्रुपद तत्पत्न्योः दृढः विश्वासः आसीत् यत् शिवस्य वचनं मिथ्या न भविष्यति इति। अतः तौ तस्य स्त्रीशिशोः नाम शिखण्डी इति निश्चितवन्तौ। शिखण्डी ललितकलासु इव युद्धकलासु अपि निपुणः जातः। पुरुषवेषेण गत्वा सः द्रोणाचार्यात् धनुर्विद्याम् अधिगृहीतवान्। यदा सः विवाहयोग्यवयस्कः जातः तदा अपि तदीयं स्त्रीत्वं तु न अपगतम्।
अतः द्रुपदस्य चिन्ता जाता एतस्मै अपत्याय वधूः अन्वेष्टव्या उत वरः अन्वेष्टनीयः इति। अन्ते पत्न्याः सूचनानुगुणं सः निर्णीतवान् यत् वध्वन्वेषणम् एव युक्तकरम् इति। दशार्णदेशस्य राज्ञः हिरण्यरोम्णः पुत्री शिखण्डिनी। दशार्णराजः शिखण्डेन स्वपुत्र्याः दानं ससन्तोषम् अङ्गीकृतवान्। अल्पेन एव कालेन शिखण्डिनोः विवाहः यथाविधि सम्पन्नः। विवाहानन्तरं शिखण्डिनी ज्ञातवती यत् पतित्वेन स्थितः अपि स्त्रीजनः एव इति। अतः सा एतां वार्तां पितरम् उक्तवती। एतत् श्रुत्वा नितरां क्रुद्धः हिरण्यरोमा द्रुपदाय वार्तां प्रेषितवान्। भवतः अपत्यं न पुमान् अपि तु स्त्री। स्त्रयपत्यम् एव पुमपत्यं कथयन् भवान् मां वञ्चितवान्। अतः अहम् अचिरात् एव ससैन्यम् आगत्य भवन्तं दण्डयिष्यामि इति। राजा द्रुपदः तत्पत्नी च एतं सन्देशं प्राप्य नितरां भीतौ। दशार्णसेनां सम्मुखीकर्तुं सामर्थ्यं न आसीत् द्रुपदस्य। अन्यच्च शिखण्डिरहस्यं यदि सर्वैः ज्ञायेत तर्हि आवाम् उपहासपात्रतां गच्छेव इति आतङ्कः आसीत् तयोः। अतः तौ चिन्ताक्रान्तौ जातौ। मातापित्रोः एतद् दुःखं द्रष्टुम् असमर्थः अभवत् शिखण्डी। सः प्राणत्यागार्थं वनम् अगच्छत्। तत् वनं हूणापर्णनामकस्य यक्षस्य निवासस्थानम् आसीत्। शिखण्डी अन्नपानादिकं परित्यज्य प्रायोपवेशार्थम् एकत्र उपविष्टः। तस्य एतं प्रयत्नं दृष्ट्वा स्थूणापर्णः अपृच्छत्, किमर्थम् एतादृशे साहसकार्ये प्रवृत्तिः इति। मम कष्टं वर्णनातीतं, केनापि निवारयितुम् अशक्यं तत् इति अवदत् शिखण्डी। तदा यक्षः स्वपरिचयम् उक्त्वा, अहं कुबेरस्य मित्रम्, वरदानेन भवत्समस्यायाः परिहारं कर्तुं शक्तिः अस्ति मम इति असूचयत्। शिखण्डी स्वसमस्यां विस्तरेण निवेद्य उपस्थितां विपदम् अपि अकथयत्। एतत् श्रुतवतः यक्षस्य हृदये करुणा उत्पन्ना, किन्तु स्त्रियं शाश्वतरूपेण पुरुषं कर्तुं सामर्थ्यं न आसीत् तस्य। अतः सः अवदत्, भवत्समस्यायाः निवारणार्थं कश्चन उपायः स्फुरितः मम मनसि। अल्पकालार्थं मम पुरुषत्वं स्वीकृत्य भवता स्त्रीत्वं मह्यं दातव्यम्। तेन युद्धापायः अपगतः भविष्यति। केषाञ्चित् दिनानाम् अनन्तरं मम पुरुषत्वं मह्यं प्रत्यर्पणीयम् इति। शिखण्डी एतं प्रस्तावम् अङ्गीकृत्य पुरुषत्वं प्राप्य आनन्देन प्रासादम् आगत्य पितरं सर्वं निवेदितवान्। एतत् श्रुतवतः द्रुपदस्य आनन्दः असीमः। सः दशार्णराजाय सन्देशं प्रेषितवान्, मम अपत्यं पूर्णरूपेण पुंलक्षणोपेतम् इत्यत्र नास्ति सन्देहलेशः अपि। यदि सन्देहः तर्हि स्वयं परीक्षितुम् अर्हन्ति भवन्तः इति। दशार्णराजः विश्वासार्हजनद्वारा परीक्षां कारितवान्। शिखण्डिनः पुरुषत्वं यदा प्रत्यक्षसिद्धम् अभवत् तदा सः पुत्रीं पतिगृहं प्रेषितवान्। युद्धघोषणरूपं यत् धार्ष्ट्र्यं प्रदर्शितं तदर्थं क्षमां प्रार्थितवान् च। अत्रान्तरे कदाचित् कुबेरः विमानम् आरुह्य स्थूणापर्णस्य वनम् आगतवान्। स्त्रीरूपी स्थूणापर्णः लज्जया एव तस्य पुरतः उपस्थितः। कुबेरः स्त्रीत्वप्राप्तेः कारणं पृष्टवान्। स्थूणापर्णः प्रवृत्तं निवेदितवान्। सर्वं श्रुत्वा कुपितः कुबेरः, भवतः स्त्रीरूपम् एव स्थिरं भवतु इति शापं दत्तवान्।
स्थूणापर्णः शापविमोचनं बहुधा यदा प्रार्थितवान् तदा कुबेरः शिखण्डिनः मरणस्यानन्तरं भवता पुरुषत्वं प्राप्यते इति उक्त्वा ततः निर्गतवान्। शिखण्डी तु आनन्देन कौटुम्बिकजीवनं यापितवान्। पुत्रस्य पुरुषत्वप्राप्तिं दृष्ट्वा द्रुपदः तत्पत्नी च नितरां सन्तुष्टौ। केषाञ्चित् मासानाम् अनन्तरं शिखण्डी यक्षाय दत्तं वचनं स्मृतवान्। ततः तस्य मनः मुकुलितं जातम्। एकदा सः पुरुषत्वस्य प्रत्यर्पणार्थं तद्वनं गतवान्, यत्र पूर्वं स्थूणापर्णः आसीत्। किन्तु कुबेरस्य शापस्य कारणतः स्थूणापर्णः स्वकीयं पुरुषत्वं प्रतिप्राप्तुं न शक्तवान्। एवं शिखण्डिनः पुरुषत्वं स्थिरं जातम्। एवं शिखण्डिकथां श्रावयित्वा भीष्मः दुर्योधनम् अवदत्, अम्बा एव इदानीं शिखण्डिरूपेण अस्ति। स्त्रीनामधारी स्त्रीचरित्रवान् जनो वा यदि पुरतः भवति तर्हि अहं तस्मिन् मम शस्त्रप्रयोगं न करोमि इति मम प्रतिज्ञा अस्ति। तत्कारणतः एव अहं शिखण्डिनी शस्त्रं प्रयोक्तुं तं मारयितुं वा न शक्नोमि इति अनुवर्तते।